या कुन्देन्दु तुषारहार या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा निःशेषजाड्यापहा। भगवतीं मातरं सरस्वतीं नमस्कृत्य इदानीम् अद्यतनं पाठम् आरभे। भवन्तः जानन्ति इदानीं वयं चाणक्यनीतिं पठामः। अत्र द्वितीयः श्लोकः वर्तते। अस्मिन् श्लोके आचार्य चाणक्यः प्रयोजनम् अस्याः चाणक्यनीतेः सम्प्रति वदति। अर्थात् इयं नीतिः यदि केनचित् पुरुषेण यदि सम्यक् रूपेण अधीयते निश्चयेन तस्य जीवने कानि कानि परिवर्तनानि भविष्यन्ति, किं प्राप्यं भविष्यति तद्विषये इदानीं निगदति। भवन्तः जानन्ति प्रयोजनं विना कश्चिदपि जनः कस्मिंश्चिदपि कार्ये प्रवृत्तो न भवति। अतः शास्त्रकारैः यत् किमपि निगदितं तद्विषये पूर्वं तस्य प्रयोजनमपि उक्तं। यथा चाणक्यः अपि स्वकीयं प्रयोजनम् इदानीं वदति। मया चाणक्यनीतिः मया इयं नीतिः रचिता, अस्याः नीतेः प्रयोजनं किं वर्तते तद्विषये अस्मिन् श्लोके चाणक्यः स्पष्टरूपेण कथयति। साहित्यशास्त्रे यदा वयं लक्षणग्रन्थानि यदा वयं पठामः तत्समये तत्र लक्षणकाराः शास्त्र अध्ययनात् शास्त्रस्य अध्ययनात् पूर्वं प्रयोजनम् उक्तवन्तः। यथा वयं पठामः काव्यप्रकाशे यथा प्रयोजनं काव्यस्य किं प्रयोजनं विद्यते तर्हि सः पूर्वं वदति, पुनश्च तस्य हेतुः वदति, पुनश्च तस्य स्वरूपं वदति, पुनश्च तत्स्वरूपेण सम्बन्धाः अंशाः तेन स्पष्टीक्रियन्ते। तो तर्हि प्रयोजनं मुख्यं विद्यते। प्रथमस्तावत् इष्टस्य अभिवादनं, इष्टस्य वन्दनं, तत्पश्चात् यस्य ग्रन्थस्य रचना क्रियते ग्रन्थकृता तदभिलक्ष्य प्रयोजनं ग्रन्थकारेण वा पुनः लक्षणग्रन्थकारैः वा पूर्वं निगदितं। यथाहम् इदानीं काव्यप्रकाशकारस्य चर्चां करोमि। काव्यप्रकाशकारः मम्मटः, अतः तेन किं पूर्वं कृतं, प्रयोजनम् अभिवादनात् परं प्रयोजनं निगदितम्। काव्यं यशसे अर्थकृते व्यवहारविदे शिवेत रक्षतये सद्यः परनिवृतये कान्तासंमिततयोपदेशयुजे इति प्रयोजनं निगदितम्। प्रयोजनम् उद्दिश्य एव पाठकाः जनाः तस्मिन् शास्त्रे तस्मिन् ग्रन्थे स्वात्मानं प्रवर्तयति। एतदर्थम् अत्रापि चाणक्यः पूर्वविदुषां प्रयोजनमधिकृत्य तत्र प्रयोजनपरम्परामधिकृत्य स्वकीयाम् अस्य ग्रन्थस्य अपि प्रयोजनं सः निगदति। पश्यन्तु, अधीत्येदं यथा शास्त्रं नरो जानाति सत्तमः धर्मोपदेशविख्यातं कार्यात् कार्यं शुभम्।
अधीत्येदं यथा शास्त्रं नरो जानाति सत्तमः धर्मोपदेशविख्यातं कार्याकार्यं कार्याकार्यं शुभाशुभम्। अनुष्टुप् छन्दसा निबद्धम् इदं पद्यम् अत्र वयं दृष्टवन्तः। इदानीम् अत्र वयं पश्यामः कानि सन्ति सन्धियुक्तपदानि। अधीत्येदम्, अधीत्येदम्, अधीत्य इदम् इति अधीत्येदम्। अत्र आदिगुणः इति सूत्रेण गुणसन्धिः अत्र प्रवर्तते। अतः किं भवति? अधीत्य इदम् अधीत्येदम्। पुनश्च पश्यन्तु, यथा शास्त्रम्, अत्र नास्ति सन्धि, नरो जानाति, नरो जानाति। अत्र हसिच इति सूत्रेण किं भवति? हसिच इति सूत्रेण अत्र सकारस्य स्थाने रु पुनश्च उ पुनः गुणादेशः भवति, गुणः भवति, तदा एव भवति नरो जानाति। पृथक् कुर्मः नरः, पृथक् कुर्मः नरः जानाति। अत्र पश्यन्तु, यथा शास्त्रं नरः इत्यत्रापि सन्धि वर्तते, अनुस्वार सन्धि। अत्र यथा शास्त्रं नरः, अत्र मौनुस्वारः इति सूत्रेण तत्र पदान्तस्य मकारस्य अनुस्वारः सञ्जातः, यथा शास्त्रं नरः। एवं तो अधीत्येदम् अधीत्य इदं, यथा शास्त्रं नरः, यथा शास्त्रं नरः, नरो नरो जानाति, नरः जानाति। इदानीं पश्यन्तु, धर्मोपदेश विख्यातम् इत्यस्मिन् पदे समासे सन्धिः वर्तते। यथा पश्यन्तु, धर्मोपदेश, धर्मोपदेश विख्यातम्, धर्म उपदेश विख्यातम् इति धर्मोपदेश विख्यातम्। धर्मस्य उपदेशः धर्मोपदेशः, धर्मस्य उपदेशः इति धर्मोपदेशः। अत्र षष्ठी तत्पुरुष समासे यदा सन्धिः क्रियते तदा गुणसन्धिः भवति, यदा समासे सन्धिः अस्मिन् पदे वर्तते। पश्यन्तु, कार्याकार्यं, कार्यं च अकार्यं च, कार्यं च अकार्यं च इति तयोः समाहारः इति कार्याकार्यम्। अत्र अकः सवर्णे दीर्घः इति सूत्रस्य प्रवृत्तिः भवति। कार्य अकार्य, कार्य अकार्यं, कार्याकार्यं। पुनश्च तथा एव शुभाशुभं, शुभं च अशुभं च। इदानीं शुभम् अशुभं तत्र अत्रापि एकः सवर्णे दीर्घः इति सूत्रस्य अत्र प्रवृत्तिः सञ्जायते, तदा भवति शुभाशुभम्। पश्यन्तु, इदानीं वयं दृष्टवन्तः कानि सन्ति सन्धियुक्तपदानि। वयम् इदानीम् एतस्य श्लोकस्य अन्वयं विधास्यामः। अन्वये इदानीम् अत्र क्रिया का अस्ति? जानाति, पुनः कः जानाति? नरः जानाति। कीदृशः नरः जानाति? सत्तमः नरः जानाति। सत्तमः नरः किं जानाति? सत्तमः नरः शुभाशुभं जानाति। सत्तमः नरः किं जानाति? सत्तमः नरः कार्याकार्यं जानाति। सत्तमः नरः किं जानाति? न तो कार्याकार्यं शुभाशुभं। कथं भूतं कार्याकार्यं वा कथं भूतं शुभाशुभं? धर्मोपदेश विख्यातं कार्याकार्यं शुभाशुभम्। अत्र शुभाशुभं कार्याकार्यम् इत्यनयोः पदयोः विशेषणत्वेन प्रयुक्तं विद्यते धर्मोपदेश विख्यातम्। धर्मोपदेश विख्यातम् इति पदं कार्याकार्यं शुभाशुभम् इत्यनयोः द्वयोः पदयोः कृते विशेषणत्वेन प्रयुक्तं विद्यते। एतदर्थं समानलिङ्गं, समानवचनं, समानविभक्ति भवद्भिः अत्र द्रष्टुं शक्यते। अत्र पश्यन्तु, तो जानाति, कः जानाति? नरः जानाति। कीदृशः नरः जानाति? सत्तमः नरः जानाति। सत्तमः नरः किं जानाति? सत्तमः नरः तत्र
शुभाशुभं जानाति, सप्तमः नरः किं जानाति, सप्तमः नरः कार्यं कार्यं जानाति, सप्तमः नरः कार्याकार्यं शुभाशुभं कथं भूतं जानाति, तर्हि सप्तमः नरः धर्मोपदेश विख्यातं कार्याकार्यं शुभाशुभं जानाति। इदानीं सप्तमः नरः किं कृत्वा धर्मोपदेश विख्यातं कार्याकार्यं शुभाशुभं जानाति। तो सप्तमः नरः अधीत्य धर्मोपदेश विख्यातं कार्याकार्यं शुभाशुभं जानाति। सप्तमः नरः धर्मोपदेश विख्यातं कार्याकार्यं शुभाशुभं किं कृत्वा जानाति, अधीत्य जानाति। किम अधीत्य जानाति, इदम अधीत्य जानाति। इदम केन प्रकारेण अधीत्य जानाति, तर्हि इदम यथा शास्त्रम अधीत्य जानाति। एवं अस्माभिः अन्वयः विधास्यते। क्रमाणां पदानाम् अत्र न्यासः अस्माभिः प्रश्नेन सह यदि क्रियते चेत् तर्हि सर्वाणि पदानि स्वयमेव आगमिष्यन्ति। अतः पश्यन्तु, अस्मिन् श्लोके क्रिया का वर्तते, क्रिया अस्ति जानाति, कर्ता का अस्ति नरः। नरः इत्यस्य विशेषणं किं, सप्तमः। कर्मपदं किं वर्तते, कार्यं कार्यं शुभाशुभं। तस्य विशेषणत्वेन आगतं पदं वर्तते धर्मोपदेश विख्यातं। पुनश्च अत्र धर्मोपदेश विख्यातं कार्याकार्यं शुभाशुभम् इत्यस्य पदस्य कृते तत्र पूरकवाक्यरूपेण किम् आगतमस्ति, यथा शास्त्र इदं यथा शास्त्रम् अधीत्य। अतः एवं भवति अस्य वाक्यस्य सम्पूर्तिः अन्वयश्च स्थितिः। इदानीं वयम् अत्र कानि सन्ति समस्तपदानि वयं द्रक्ष्यामः। कानि सन्ति समस्तपदानि वयं द्रक्ष्यामः। पश्यन्तु, यथा शास्त्रं, शास्त्राणि अनतिक्रम्य अत्र शास्त्रम् अनतिक्रम्य इति यथा शास्त्रं, तो यथा शास्त्रम् इत्यत्र अव्ययभावसमासः वर्तते। यथा शब्दस्य शास्त्र शब्देन सह समासः यदा भवति तदा अव्ययभावसमासः भवति। विग्रहं कुर्मः, शास्त्रम् अनतिक्रम्य इति यथा शास्त्रम्। पश्यन्तु, धर्मोपदेश विख्यातम् इति पदं विशेषणत्वेन प्रयुक्तं विद्यते। अतः एतस्मिन् पदेपि समासः अस्ति। पश्यन्तु कीदृशः समासः अस्ति, वयं विग्रहेण ज्ञास्यामः। धर्मोपदेश विख्यातम्, धर्माणाम् उपदेशः वा धर्मस्य उपदेशः धर्मोपदेशः। धर्मस्य उपदेशः धर्मोपदेशः। अत्र षष्ठी तत्पुरुष समासः। धर्मोपदेशेषु यत् विख्यातं तत् धर्मोपदेश विख्यातम्। इदानीं तत् एवं कर्तव्यं। धर्मोपदेश पुनश्च धर्मस्य उपदेशः धर्मोपदेशः। अत्र षष्ठी तत्पुरुष समासः। धर्मोपदेशेषु विख्यातं यत् तत् धर्मोपदेश विख्यातं तत् धर्मोपदेश विख्यातम्। अत्र कार्याकार्यं शुभाशुभम् इत्यनयोः पदयोः कृते विशेषणत्वेन अत्र समागतं विद्यते। तर्हि अत्र विशेषणत्वेन इदानीं वयम् अत्र बहुव्रीहि समासः अत्र उच्यते। कार्याकार्यं कार्यं च अकार्यं च। अत्र इत्यनयोः कः अस्ति, प्रतिकूलस्थितिः वर्तते। कार्यम् अकार्यम्। अत्र समाहार द्वन्द्व समासः, अत्र द्वन्द्व समासः अस्ति, समाहार द्वन्द्व। अत्र समाहार द्वन्द्वे अत्र नपुंसकलिङ्गत्वं समाहारे भवति।
अतः कार्या कार्यम शुभाशुभम इत्यत्रापि शुभम च अशुभम च इत्यत्रापि अस्ति द्वंद्व समासः। द्वंद्व समासः अत्र समाहार द्वंद्व, समाहार द्वंद्वः। अत्र अस्तु इदानीं वयं ज्ञातवन्तः यत् कानि सन्ति समस्तानि पदानि। पुनश्च वयं ज्ञास्यामः अस्य श्लोके, अस्मिन् श्लोके आगतानां पदानां परिचयम्। अत्र पश्यन्तु, सत्तमः, अत्र प्रातिपदिकं किमस्ति? सत्तम, सत्तम इति प्रातिपदिकं वर्तते। तस्य रूपाणि रामवत् चलन्ति। अजन्त अकारान्त पुल्लिङ्ग शब्दः। इदं पदं विशेषण पदं वर्तते। नरस्य इति विशेषणम् अस्ति। एतदर्थम् अत्र समानलिङ्गं, समानवचनं, समान विभक्ति भवद्भिः द्रष्टुं शक्यते। अत्र पश्यन्तु, सत्तमः प्रातिपदिकं सत्तम, अजन्त अकारान्त पुल्लिङ्ग शब्दः, तस्य रूपाणि रामवत् चलन्ति। अस्मिन् पदे प्रथमा विभक्ति एकवचनं विद्यते। पुनश्च पश्यन्तु, नरः, नरः प्रातिपदिकं नर, अजन्त अकारान्त पुल्लिङ्ग शब्दः। पुनश्च अत्र पश्यन्तु, रामवत् रूपाणि। अस्य अस्मिन् पदे प्रथमा विभक्ति एकवचनं विद्यते। पुनश्च पश्यन्तु, इदम्, इदम् इत्यस्मिन् पदे तत्र इदम् एव पदं वर्तते। इदम् एव प्रातिपदिकमस्ति। सर्वनाम शब्दः विद्यते। अस्य रूपाणि तिसृलिङ्गेषु चलति। अत्र पश्यन्तु, इदम् इत्यस्य प्रयोगः पूर्वं निगदितं राजनीतिसमुच्चयम् इत्यस्य कृते समागतं वर्तते। अतः इदम् इत्यत्र इदं शब्दस्य नपुंसकलिङ्गे एव द्वितीया विभक्तौ एकवचने एव भवति। इदम् इमेमानि, इदम् इमेमानि। अतः द्वितीया विभक्तौ एकवचने एव भवति इदं नपुंसकलिङ्गे। इदं सर्वनाम शब्दे शब्दस्य द्वितीया विभक्तौ एकवचने भवति इदं। पुनश्च पश्यन्तु, अधीत्य, पुनश्च पश्यन्तु, यथाशास्त्रम्, यथाशास्त्रम् इति प्रातिपदिकं यथाशास्त्र। पुनश्च अत्र प्रथमा विभक्तौ एकवचने एव यथाशास्त्रं भवति। अत्र समासः विद्यते, अतः प्रथमा विभक्तौ एकवचने एव वर्तते। पुनश्च पश्यन्तु, अधीत्य, अत्र आदि उपसर्ग पूर्वक इण्गतौ धातुः इङ् अध्ययने धातुः वर्तते। इङ् अध्ययने इति धातुः अस्ति। अतः अत्र अधि इङ्, अत्र पश्यन्तु, अधि उपसर्गः वर्तते। एतदर्थम् इङ् धातोः पूर्वे उपसर्गस्य आगमनस्य कारणात् अत्र त्वा प्रत्ययस्य स्थाने लेप् प्रत्ययः भवति। अतः भवति किम्? अधीत्य, अधीत्य। पुनश्च पश्यन्तु, धर्मोपदेश विख्यातं प्रातिपदिकं धर्मोपदेश विख्यात, अजन्त आकारान्त नपुंसकलिङ्ग शब्दः। अत्र अस्य द्वितीया विभक्तौ एकवचने भवति धर्मोपदेश विख्यातं। रूपाणि फलवत् चलन्ति। फलं फले फलानि, पुस्तकं पुस्तके पुस्तकानि, पुस्तकं पुस्तके पुस्तकानि, फलं फले फलानि, तथा विख्यातं विख्याते विख्यातानि। अत्र कार्याकार्यं शुभाशुभम् इत्यनयोः पदयोः विशेषणत्वेन समागतमस्ति। अतः पश्यन्तु, कार्याकार्यं प्रातिपदिकं कार्य अजन्त अकारान्त नपुंसकलिङ्ग शब्दः। इदानीम् अत्र प्रथमा विभक्तिः एकवचनं विद्यते अस्मिन् पदे। शुभाशुभम् अपि अजन्त आकारान्त नपुंसकलिङ्ग शब्दः अस्ति। प्रथमा विभक्तिः एकवचनं विद्यते अस्मिन् पदे। इदानीं वयं ज्ञातवन्तः कानि सन्ति पदानि, तेषां कः परिचयः भविष्यति इति वयं ज्ञातवन्तः, सम्यक् रूपेण दृष्टवन्तः। इदानीं वयं अस्य पुनश्च अन्तिमे अस्ति जानाति क्रिया। जानाति क्रिया अस्ति, तस्य परिचयमपि स्वीकुर्मः। तत्र ज्ञा धातोः ज्ञावबोधने धातुः वर्तते। तस्य लट् लकारस्य प्रथमपुरुषस्य एकवचनस्य इयं क्रिया अस्ति जानाति।
अस्तु वयं दृष्टवन्तः कानि सन्ति पदानि तेषां कः परिचयः इदानीं वयं ज्ञास्यामः व्याख्यां का व्याख्या अस्ति अस्य श्लोकस्य सत्तमः उत्तमः श्रेष्ठः नरः मनुष्यः इदं राजनीति समुच्चयम् पश्यन्तु पूर्वमहं राजनीति समुच्चयम् इत्यत्र समुच्चयः उक्तवान् आसम् परन्तु अत्र एवं स्पष्टी भवति इदम् इति पदस्य प्रयोगेण अत्र राजनीति समुच्चयम् इति पदं नपुंसकलिङ्गे अस्ति अस्तु राजनीति समुच्चयः इति अस्माभिः विवक्तुं शक्यते यतोहि राजग्राह्यः नीतिः राजनीतिः तस्याः समुच्चयः समूहः इति राजनीति समूहः एवमपि भवति परन्तु तत्र ग्रन्थ विषयत्वेन समागतमस्ति काव्यत्वेन समागतमस्ति तत्र नपुंसकलिङ्गे एव तस्य प्रयोगः विहितः वर्तते अत्र इदं राजनीति समुच्चयं यथा शास्त्रं विधिपूर्वकम् अधीत्य अध्ययनं कृत्वा धर्मोपदेश विख्यातं वेदादिशास्त्रेषु प्रसिद्धं कार्याकार्यं कृत्याकृत्यं शुभाशुभं पुण्यापुण्यं जानाति तर्हि सम्यक् रूपेण बोधं करोति संपूर्ण सम्यक् रूपेण ज्ञानं करोति एवमस्ति वेत्ति जानाति वेत्ति एवमपि वयं वक्तुं शक्नुमः पश्यन्तु व्याख्या अस्माभिः दृष्टा एकवारं पुनः पश्यन्तु अधीत्येदं यथा शास्त्रं नरो जानाति सत्तमः धर्मोपदेशविख्यातं कार्याकार्यं शुभाशुभं यानी उत्तमः नरः उत्तमः मनुष्यः इदं राजनीति समुच्चयं सम्यक् अधीत्य अस्य राजनीति समुच्चयस्य सम्यक् प्रकारेण अध्ययनं कृत्वा धर्मोपदेशकाः ये वेदादिग्रन्थाः सन्ति तेषु अतीव प्रसिद्धाः उपदेशाः सन्ति तान् उपदेशान् अधिकृत्य लोके किं कर्तुं योग्यमस्ति किं कर्तुं योग्यं नास्ति किं पुण्यमस्ति कस्य कार्यस्य करणेन पुण्यं शुभम् अस्माकं जीवने शुभं भवति और कस्य कार्यस्य करणेन शुभं भवति कस्य कार्यस्य अकरणेन अशुभं भवति एवं अस्माभिः एवं जनः मनुष्यः जानाति यदि अस्य राजनीति समुच्चयस्य यः उत्तमः जनः अध्ययनं करोति शास्त्रानुकूलम् अध्ययनं करोति तर्हि वेदादिशास्त्रेषु यद् निगदितं वर्तते कृत्यानाम् अकृत्यानां कृते पुण्यापुण्यानां विषये यद् निगदितं वर्तते तद् विषये इदं शास्त्रम् अधीत्य एव सः उत्तमः जनः सर्वं ज्ञास्यति अयमाशयः वर्तते पश्यन्तु अत्र वेदादि शास्त्राणि तु अतीव बृहत्तमानि वर्तन्ते परन्तु अत्र चाणक्यः स्पष्टरूपेण निगदति वेदादीन् अधीत्य कश्चित् जनः स्वकार्येषु सम्यक् रूपेण प्रवर्तते कार्ये त्रुटिः न स्यात्
कार्यं शुभम स्यात्, कार्यम् अशुभम न स्यात्। अतः सः वेदादि ग्रंथेभ्यः यद् अधीतं तत् सम्यक् रूपेण कार्येषु अपि तद् व्यवहरति। अतः तो वेदानां ये अध्ययनं कृतवन्तः ते तु प्रवृत्ताः भवन्ति, परन्तु यदि वेदादीन् न अध्ययनं कृतवन्तः, वेदादीन् न अधीतवन्तः ये केऽपि, तर्हि अस्माकीना या चाणक्यनीतिः वर्तते, यदि एतां चाणक्यनीतिं कश्चित् अध्ययनं करोति, कश्चित् अधीते, निश्चयेन सः स्वकीय जीवने किं कृत्यमस्ति, किं कार्यमस्ति, किं कर्तुं योग्यमस्ति, किं कर्तुं योग्यं नास्ति, कस्य कारणस्य करणेन शुभं भवति, कस्य कारणस्य कार्यस्य करणेन किम् अशुभं भवति, कीदृशम् अशुभं भवति, तद् सर्वं वेदादिशास्त्रेषु अपि निगदितम् अस्ति। तद् तस्मात् तेभ्यः स्वीकृत्येव अहम् अस्मिन् ग्रन्थे योजितवान् अस्मि, और श्रेष्ठः जनः तद् विषयं सम्यक् रूपेण ज्ञास्यति। एतां चाणक्यनीतिं मम नीतिं ज्ञात्वा सम्यक् अधीत्य। एवमस्ति अस्य श्लोकस्य आशयः। अब यहाँ पर हम इसका हिंदी अर्थ भी समझ लेंगे। यहाँ पर ये बताया गया है कि जो आचार्य चाणक्य हैं वो कह रहे हैं, इस श्लोक में अपना प्रयोजन बता रहे हैं कि देखिए, ये जो मैंने राजनीति समुच्चय, जिसको हम चाणक्य नीति के रूप में जानते हैं, इसका एक राजनीति समुच्चय भी रखा, क्योंकि राजा की जो नीति है, उनका नीति का कई बहुत प्रकार की नीतियों का वर्णन किया गया है, इसलिए इसका राजनीति समुच्चय रखा। तो कहते हैं जो श्रेष्ठ व्यक्ति इसका विधि पूर्वक बहुत अच्छी प्रकार से अध्ययन करेगा, तो निसंदेह वो वेदादि शास्त्रों में जो प्रसिद्ध बातें हैं, उपदेश हैं, उन उपदेश को के आधार पर वो जो है जीवन में क्या करने योग्य है और क्या करने योग्य नहीं है ना। पुण्य यानी कार्य और अकार्य के विषय में, और शुभ और अशुभ दोनों के विषय में दोनों को अच्छी तरह से जान सकेगा। अर्थात कि धर्मोपदेशक हमारे कौन है, हमारे वेदादि ग्रंथ, तो उनमें प्रसिद्ध है, उनमें क्या कहा गया है, उनमें मनुष्यों के कार्य कौन सी बातें करने योग्य हैं, कौन से कार्य करने योग्य हैं, कौन से करने योग्य नहीं है, किन कर्मों को करने से पुण्य और अपुण्य प्राप्त होता है। तो उन सब को इसका अध्ययन करके, इस शास्त्र का अध्ययन करके, वे मनुष्य जो श्रेष्ठता की पात्रता रखते हैं, वो अवश्य ही ये सब पुण्य और पुण्य के विषय में, कार्य और अकार्य के विषय में, जो कि जो धर्म वेदादि ग्रंथों में बहुत प्रसिद्ध है, कार्य और कार्य के विषय में वेदादि ग्रंथों में जिनकी चर्चा की गई है, बहुत प्रसिद्ध है, ऐसे जो कार्य और अकार्य हैं, शुभ और अशुभ हैं, उन सभी को इस हमारे राजनीति समुच्चय को पढ़ करके सभी लोग क्या करेंगे, सभी लोग अच्छी तरह से, सभी लोगों के विषय में नहीं बताया, यहाँ पर श्रेष्ठ लोग, श्रेष्ठ व्यक्ति जान सकेगा, जानेगा, जानता है। ये बात इन्होंने वर्तमान काल में प्रयुक्त की है। इसका आशय ये है कि जब इसको पढ़ेगा तो उसका परिष्कार होगा। तो प्रयोजन भी आपका स्पष्ट हो गया कि अगर आप चाणक्य नीति राजनीति समुच्चय को यदि आप पढ़ते हैं तो निसंदेह बहुत सारी बातें जो वेदादि ग्रंथों में कही गई हैं, करने न करने योग्य काम, पुण्य अपुण्य काम, पुण्य अपुण्य भाव, इन सबों को इस हम राजनीति समुच्चय के अध्ययन से समझ जाएंगे। इसका अध्ययन हम इसका सार समझ जाएंगे, ये आशय इसमें बताया गया। इसमें जो है अनुष्टुप छंद का प्रयोग पूर्व की भांति किया है इन्होंने, और बहुत ही सुंदर प्रयोजन बताया है।
कि आपको बहुत सारे ग्रंथ तो नहीं पढ़ने हैं और जो चीजें वहां हैं मैंने इसको संक्षेप में यहाँ बता दिया है। तो इसका भी यदि अनुकरण करेंगे तो आपको कार्यकारी के विषय में जानकारी हो जाएगी। तो इस प्रकार जो है चाणक्य की दूरदर्शिता, चाणक्य की कुशाग्रता, चाणक्य का नैपुण्य आप सभी को इस चाणक्य नीति में देखने को अब आगे के श्लोकों में मिलेगा। तो इसके बाद वो अगले श्लोक में जो है ये बताएंगे कि मैंने इनको क्यों रचा है, क्यों लिखा है, अपनी बात को अभिव्यक्त करने के लिए मैंने क्या उनका उद्देश्य क्या है। तो वो आगे बताएंगे कि संसार में जो लोगों के अंदर सही नीति के अभाव में मार्ग भ्रष्टता होती है, उन्हें पता नहीं चलता कि हमें किस मार्ग की ओर प्रवृत्त होना है, किस मार्ग की ओर जाना है, इसका ज्ञान नहीं हो पाता। तो जैसे उन्हें अपने जीवन में अनुभूत हुआ कि मैं जहां से चला वहां से मुझे खुद पता नहीं था कि मुझे क्या करना है, लेकिन ईश्वरानुकंपा से और अपने संकल्प के प्रति दृढ़ होकर के मैं आगे बढ़ता गया। और उन बढ़ते के दौरान जो है यदि किन्हीं ग्रंथों का मैंने अध्ययन किया होता और बहुत सारी चीजें मुझे कोई आ करके कुछ बात बताता तो मैं आगे बढ़ पाता, लेकिन यदि मुझे नहीं मिला है, मुझे जिन चीजों का ज्ञान नहीं हुआ था पहले, मैं उन सभी चीजों को अपने इस अनुभव में ला करके उसको अनुभूत करके मैंने इसमें बताया है, ताकि सामान्य मनुष्यों से लेकर विशिष्ट पुरुषों तक, राजनीति के पुरोधाओं को तक हमारी बात पहुंचे और उनका जीवन क्रमिक हो, व्यवस्थित हो, जिस जिस क्षेत्र में है वहां पर भी वो व्यवस्था फैलाएं, लोगों को शिक्षित दें, दोनों लोगों को तक शांति का संदेश दें, स्वयं व्यवस्थित रहें, दूसरों को व्यवस्थित रखें। तो आज की कक्षा यहीं तक है, समाप्त करते हैं। नमो नमः। नमस्कार गुरुजी। जी नमस्कार।